ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। तत्पुरुषसमासस्य प्रकरणे इदानीं वयम् अग्रे सरामः। तत्र तावत् एतावत्पर्यन्तं गतपाठे वयं यद्यत् पठितवन्तः तत् स्मरामः। गतपाठे अस्माभिः तावता सूत्रं पठितं ग्रामकौटाभ्यां च तक्षणः इति। ततः अतेशुनः, ततः उपमानादप्राणिषु, ततः उत्तरमृगपूर्वाच्च सख्नः, ततः नावोद्विगोः, ततः अर्धाच्च इति। आहत्य षट् सूत्राणि गतपाठे पठितानि। तानि सर्वाण्यपि टच् प्रत्यय विधायकानि सूत्राणि सन्ति। अस्तु, तत्र इदानीम् अग्रिमं सूत्रं प्रविश्यते। तद् सूत्रं भवति कार्याः प्राचाम् इति। अर्धाच्च इति गतसूत्रं यत् पठितं, ततः अग्रिमं सूत्रम् अष्टाध्याय्याः क्रमानुसारम् अपि इदमेव भवति। तत्र सूत्रस्य पदच्छेदं पश्यामः। यदि खारी इति शब्दस्य पञ्चमी विभक्तेः एकवचने कार्याः इति भवति, प्राचाम् इति प्राच् इत्यस्य शब्दस्य षष्ठी विभक्तेः बहुवचनान्तम् अस्ति, एवं किल? एवं तर्हि प्रकृते नावोद्विगोः इत्यस्मात् द्विगोः, अर्धाच्च इत्यस्मात् अर्धात्, टच् तत्पुरुषस्य इत्यादि सर्वम् अनुवर्तते। तत्र खारी शब्दान्तात्, तत्र सूत्रार्थः मूलकारेण दीक्षित महोदयेनापि कृतः। द्विगोः अर्धाच्च कार्याः टज्वा स्यात् इति, एवं किल? नाम तत्र खारी शब्दान्तात् द्विगोः, अयम् अस्य अर्थः अवगन्तव्यः। कथमर्थः कृतः? खारी शब्दान्तात् द्विगोः, यः सूत्रार्थः कृतः तस्य भावः अयम्। तादृशद्विगुसमासः यस्य अन्ते खारी इति शब्दः भवति, दीर्घ ईकारान्तः, तादृशात् द्विगोः अपि च अर्धपूर्वकात् खारी शब्दान्तात् तत्पुरुषात् टच् प्रत्ययः भवति इति। तर्हि टच् प्रत्ययेन अत्र भाव्यं, परन्तु तत्र शब्दभेदः वर्तते। एकः शब्दः अपेक्षितः, शब्दद्वयमपि कार्यन्तमेव अपेक्षितं, परन्तु एकः शब्दः तादृशः कार्यन्तः अपेक्षितः यः द्विगुसमासस्य अन्तावयवः भवति। द्विगुसमासस्य अन्तिमपदत्वेन खारीशब्दः स्यात्। तादृशं पदमपि, तादृशः शब्दः एकः अपेक्षितः। पुनश्च तादृशः खारीशब्दः यस्य पूर्वपदं, तादृशः कार्यन्तः शब्दः यस्य पूर्वपदम् अथवा पूर्वशब्दत्वेन तत्र अर्धशब्दः श्रूयेत। तदेव अग्रे खारीशब्दान्तात् द्विगोः अर्धपूर्वकात् खारीशब्दान्तात् तत्पुरुषाच्च इत्यर्थः। नाम एवं रीत्या अर्थः अवगन्तव्यः सूत्रार्थः। तद् लाघवेन मूले यः सूत्रार्थः उक्तः तस्य अयम् अभिप्रायः। किं? द्विगोः अर्धाच्च कार्याः इति। टज् वा स्यात्, टच् विकल्पेन भवति। कुतः विकल्पः
उत्पन्नः अथवा उपपन्नः इति चेत् प्राचां ग्रहणसामर्थ्यात् प्राचः सन्ति ये आचार्याः तेषाम् आचार्याणां मते इदम् कः टच् अस्याम् अस्याम् अवस्थायाम् अवस्थाद्वये टच् तेषां मते अन्येषां मते न भवति इति कृत्वा विकल्पः प्राचाम् इति शब्दग्रहणसामर्थ्येन सिद्धः। तत्र आदौ खारिशब्दान्तात् द्विगोः उदाहरणं ददाति। तत्र द्विखारं द्विखारी इति उदाहरणद्वयं साधयिष्यते। खारी नाम परिमाणवाचकः शब्दः एषः भवति। पदार्थस्तु एषः येन वयं परिमाणतां परिमापनं कुर्मः। यथा द्रोणादयः परिमाणवाचकाः शब्दाः भवन्ति अथवा परिमाणसाधनानि यथा द्रोणादीनि भवन्ति तद्वत् खारी अपि परिमाणसाधनरूपा वर्तते। अतः तत्र विग्रहः क्रियते। उदाहरणद्वयम् आदौ साधनीयं विकल्पेन द्विखारम् इति टच् पक्षे द्विखारी इति टजभावपक्षे द्वयोः कार्योः समाहारः इति विग्रहः क्रियते। द्विगुः द्विगुसमासः केन तद्धितार्थोत्तरपदसमाहारे च इत्यनेन ततः टच् भवति। का स्थितिः जायते द्विखारी अ इत्यवस्थायां यस्य चेत्यनेन द्विखारी इत्यत्र विद्यमानस्य ईकारस्य लोपः भवति। द्विखार आ द्विखार इति समाहारः खलु द्विगुसमाहारः खलु अतः स नपुंसकम् इत्यनेन नपुंसकत्वं भवति। अतः द्विखार सुस्थाने अम् पूर्वरूपं द्विखारम् इति रूपं सिद्ध्यति। यस्मिन् पक्षे टज् न भवति टच् न भवति नाम टच् विकल्पेन इत्युक्तं खलु तत्र कथयति टजभावपक्षे स नपुंसकम् इति नपुंसकत्वान् नपुंसकह्रस्वः। यत्र टच् न भवति तत्र द्विखारी द्वयोः कार्योः समाहारः द्विखारी इत्येव अवशिष्यते। तर्हि समाहारः खलु अतः समाहारस्य स नपुंसकम् इत्यनेन नपुंसकसंज्ञा भवति। नपुंसकत्वात् ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण ह्रस्वः भवति। ह्रस्वत्वात् द्विखारी इति श्रूयते इति पदं निर्मितं भवति। तत्र सुप्रत्ययः आयाति तस्य लुक् भवति स्वमोर्नपुंसकात् इत्यनेन। अतः द्विखारी इत्येव तिष्ठति इत्यर्थः। तत्र कथयति क्लीबत्वं लोकात् लोके नाम संस्कृतलोके नपुंसकलिङ्गे व्यवह्रियते अतः लोकादेव अत्र लिङ्गं स्वीकृतं। लिङ्गविशेषस्य विधानम् अत्र न तथा। खलु तजभावपक्षे न तत्तु अग्रिमोदाहरणविषये वक्ष्यते। मया अग्रिमपङ्क्तिः पठिता क्षन्तव्यः। किमुक्तं तजभावपक्षे स नपुंसकम् इति नपुंसकत्वान् नपुंसकह्रस्वः समाप्तं। द्विखारी इति सिद्धम्। तत्र द्विखारी इत्यत्र नपुंसकत्वं तु स नपुंसकम् इत्यनेनैव सिद्धं खलु। अतः नास्ति अपेक्षा लोकात् इति। तद् अग्रिमपङ्क्तिः भ्रमवशात् पठिता अभूत् तत्रैव सङ्गतिः करिष्यते। अस्तु एवं तर्हि द्विखारं द्विखारी इति सिद्धम्। द्वितीयः विषयः कः उक्तः? एतत्तु तादृशात् टचः उदाहरणं विकल्पेन दृष्टं खार्यन्तात् यः खारीशब्दः द्विगुसमासापन्नः भवति। अधुना तत्र अर्धपूर्वकात् खारीशब्दात् विकल्पेन टच् तस्य उदाहरणं द्रष्टव्यं वर्तते। विकल्पेन टचः उदाहरणं किम् अर्धखारम् अर्धखारी इति उदाहरणद्वयं साधनीयम् अस्ति। कार्याः अर्धम् इति विग्रहः। अर्धं नपुंसकम् इति समासः।
यथा अर्धपिप्पली इत्यादौ तद्वत् टच खारी अर्धखारी टच आ यस्येति चैतन्येन इकारलोपः अर्धखारा तत्र अर्धखार सु अं पूर्वरूपम् अर्धखारम् इति व्यवह्रियते तत्र कथयति किम् क्लीबत्वं लोकात् नाम नपुंसकत्वं प्रकृते लोकात् स्वीक्रियते अग्रे यस्मिन् पक्षे टच न भवति तत्र अर्धखारी इति पूर्ववत् समासः नाम अर्धन्नपुंसकम् इत्यनेन समासः टजभावपक्षे परवल्लिङ्गम् इति स्त्रीत्वम् यत्र टच न भवति तत्र परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन यथा अर्धपिप्पली इत्यत्र स्त्रीलिङ्गं भवति तद्वद् अत्रापि स्त्रीलिङ्गत्वं भवति इत्यर्थः एकविभक्तौ अषष्ठ्यन्तवचनात् उपसर्जनत्वाभावान्न ह्रस्वः इति एकविभक्तौ अषष्ठ्यन्तवचनम् इति तत्र इदं कुत्र पठितमासीत् एकविभक्तिचा पूर्वनिपाते तत्र इदं वार्तिकं पठितमासीत् किम् एकविभक्तावषष्ठ्यन्तवचनम् अतः उपसर्जनत्वाभावात् नाम प्रकृते उपसर्जनत्वं न भवति कस्य खारी इत्यस्य नाम सर्वविधविग्रहे कृते सत्यपि प्रकृते खार्याः अर्धम् इति खलु समासः कृतः अस्माभिः अतः प्रकृते खारी इत्यस्य उपसर्जनत्वं न भवति एकविभक्तौ अषष्ठ्यन्तवचनम् इत्यनेन यथा षष्ठ्यन्तेन इदं श्रूयमाणम् अस्ति इति कृत्वा प्रकृते उपसर्जनत्वाभावान्न ह्रस्वः उपसर्जनत्वं नास्ति इति कृत्वा गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः न भवति इत्यर्थः यथा अतिमालः इत्यादिषु अस्माभिः ह्रस्वः क्रियते स्म तादृशः ह्रस्वः अत्र नास्ति एकविभक्तिचा पूर्वनिपाते इत्यत्र पठितं यद्वार्तिकं किम् एकविभक्तावषष्ठ्यन्तवचनम् इति तद् यदि बुद्धौ अस्ति तर्हि अत्र अस्याः पङ्क्तेः समन्वयनाय क्लेशः एव नास्ति अग्रे कथयति अर्धखारी इति क्वचित् ह्रस्वान्तः पाठः अर्धखारी इति ह्रस्वान्तः पाठः अपि दृश्यते इति तादृशः पाठः यदि अस्ति इति यदि समर्थनीयः सः पाठः तदा क्लीबत्वं लोकात् तदा तु खार्यन्तस्यापि नाम टज्रहितस्यापि क्लीबत्वं लोकादेव ग्राह्यं तथा चेत् ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः वक्तव्यः इति ततः नपुंसकः ह्रस्वः तदेव ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यनेन ततः ह्रस्वः भवति इत्यर्थः एवञ्च टचः अभावपक्षे विकल्पेन रूपद्वयम् अर्धखारम् अर्धखारी नाम खारी इति परिमाणवाचकं यत् साधनं वर्तते तस्य अर्थम् इत्यर्थः एतावान् विशेषः अस्मिन् सूत्रे वर्तते खार्याः प्राचाम् इत्यत्र अधुना वयम् अग्रिमं सूत्रं पश्यामः अग्रिमं सूत्रं पठामः अग्रिमं सूत्रम् अस्ति द्वित्रिभ्यामञ्जरेः इति तत्र द्वित्रिभ्याम् इति पञ्चम्यन्तं पदं भवति पञ्चमी विभक्तेः द्विवचनं भवति अञ्जलेः तत्र अञ्जलि इति शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति अञ्जलेः इति टच अनुवर्तते तत्पुरुषस्य अधिकारः अस्ति अनुवर्तनम् अस्ति समासान्तः इत्यधिकारः अस्ति तद्धिताः इत्यधिकारः अस्ति ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यादि सर्वम् अनुवर्तते तत्र शेषपूरणेन सूत्रं व्याचष्टे तज्जुवा स्यादिति नाम कः अर्थः सूत्रस्य नाम द्वित्रिभ्यां परः यः अञ्जलिशब्दः नाम
क्रमशः द्वि इति शब्दात् परः यः अञ्जलिशब्दः अपि च त्रि इत्यस्मात् च शब्दात् परः यः अञ्जलिशब्दः तादृश अञ्जलिशब्दान्तात् तत्पुरुषात् टच् प्रत्ययः भवति स च समासान्तः। प्रकृते प्राचाम् इत्यस्य अनुवर्तनं स्वीकृतम्, अतः विकल्पेन भवति इत्युच्यमानं वर्तते। वा स्यात् इत्युक्तं खलु, अतः विकल्पेन भवति इति अर्थः अपि अस्माभिः ग्राह्यः। यतः गतसूत्रमेव वर्तते किं कार्याः प्राचाम्, ततः प्राचाम् एतस्य अनुवर्तनम् अत्रापि अस्ति इति अर्थः। अतः प्राचाम् ग्रहणसामर्थ्यात् विकल्पः स्वतः एव सिद्धः भवति। तच्च अस्माभिः कथं विकल्पः सिद्धः भवति गतसूत्रे अपि उक्तं, बहुधा प्राक्तनप्रकरणेषु अपि विचारः कृतः वर्तते। गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचाम् इत्यत्र वा अन्यत्र वा क्वापि वा बहुत्र बहुधा। तर्हि उदाहरणं किं? द्व्यञ्जलं द्व्यञ्जली इति द्वयोः अञ्जल्योः समाहारः इति खलु विगृह्यते। तत्र एवं रीत्या विगृह्यमाणे द्विगुः समासः भवति। केन? तद्धितार्थोत्तरपदसमाहारे च इत्यनेन। ततः टच् का स्थितिः आयाति? द्व्यञ्जलि, द्वि अञ्जलि अनयोः यरणसन्धिः भवति। द्व्यञ्जलि टच्, द्व्यञ्जलि अ। यस्येच्छ इत्यनेन द्व्यञ्जलि इत्यत्र लकारोत्तरवर्ति इकारस्य लोपः, द्व्यञ्जलि। ततः टच् तस्मिन् गत्वा संयुक्तः भवति, अतः द्व्यञ्जला। ततः सनपुंसकम् इत्यनेन नपुंसकत्वं भवति, द्व्यञ्जलम् इति सिद्ध्यति। इति टच् पक्षे रूपम्। यत्र तु टच् न भवति तत्र तु द्व्यञ्जलि इति समाहारः पूर्वदेव द्विगुः टजभावे सति नपुंसकह्रस्वत्वं। केन? ह्रस्व सनपुंसकम् इत्यनेन तत्रापि नपुंसकत्वं विधीयते, परन्तु तदेव ततः परं ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति। अतः द्व्यञ्जलिः। यद्यपि द्व्यञ्जलि इति शब्दः आदौ एव ह्रस्वः अस्ति, तर्हि ह्रस्वस्य ह्रस्वकरणे किं प्रयोजनं, किमर्थम् अयं तथा वदति? पर्जन्यवल्लक्षणप्रवृत्तिः इति न्यायं मनसि कृत्य वदति वा? यतः सः ह्रस्वः आदौ एव वर्तते खलु। द्व्यञ्जलि, अञ्जलिशब्दे तु लि इति आदौ एव ह्रस्वः वर्तते, अतः तस्य पुनः अस्तु सनपुंसकमिति नपुंसकत्वम् अस्ति, पुनः नपुंसकत्वे सत्यपि पुनः नपुंसकह्रस्वत्वम् इति चेत् एतेन उक्तं, तर्हि पर्जन्यवल्लक्षणप्रवृत्त्या वा साधनीयम् अथवा एतस्य वचनस्य अपेक्षा एव नास्ति। कुतः? अञ्जलिशब्दस्य स्वतः एव मूलशब्दस्य एव ह्रस्वत्वात्, ह्रस्वान्तात् इति अत्र विषयः। ततः अग्रे कथयति, अतद्धितलुकीत्येव, नाम घोरतद्धितलुकी इत्यस्मात् सूत्रात् प्रकृते अपि अतद्धितलुकी इति अनुवर्तते इत्यर्थः। तस्य नाम यत्र तद्धित लुक् जातः वर्तते, तद्धित प्रत्ययस्य लुक् जातः वर्तते, तत्र न, तत्र टच् न इत्यर्थः। यत्र तु अतद्धित लुकी इत्येव इत्युक्तं खलु। यत्र तु तद्धितः तद्धित प्रत्ययः श्रूयते तत्र तु टच् भवत्येव। यद्यपि गत उदाहरणे द्व्यञ्जलं द्व्यञ्जलि इत्यत्र तत्र तद्धित प्रसङ्गः नास्ति, तत्तु तद्धित भिन्नः विषयः वर्तते, परन्तु तद्धित प्रत्ययस्य यत्र प्रसङ्गः वर्तते तत्र तु न तद्धितलुकी, नाम तद्धितलुकी सति टच् न भवति इति अतद्धितलुकी इत्यस्य अर्थः
यथा पूर्वं विद्यमानेषु सूत्रेषु स्वीकृतः तद्वद अत्रापि अंजलिभ्यां क्रीत इति द्वाभ्याम् अंजलिभ्यां क्रीतः इत्यस्मिन् अर्थे तत्र कथयति अग्रे अंजलिशब्दः अंजलिपरिमितधान्यादौ वर्तते केवलस्य अंजलेः मूल्यत्वासंभवात् इति अतः प्रकृते तद्धित प्रत्यय संदर्भे अंजलिशब्दः प्रकृते सोऽपि परिमाणवाचकः स्वीक्रियते अतः उच्यते किम् अंजलिपरिमितधान्यादौ तत्र परिमाणत्वात् ठञ् ठञ् प्रत्ययः भवति आर्हादगोपुच्च संख्या परिमाणात् तेन तु ठक् भवति ठञ् प्रत्ययः प्रकृते वर्तते अध्यर्धपूर्वदिगोर् तेन तु लुक् भवति परन्तु अत्र क्रीतार्थे तद्धितीयः ठक् भवति इति कश्चन वदन्नस्ति तर्हि परिमाणत्वात् ठञ् केन भवति इति द्रष्टव्यं यत् व्याख्यात्रा उक्तम् अस्तु सोऽपि विषयः तद्धितेषु स्पष्टः भविष्यति परिमाणत्वात् प्रकृते ठञ् इति प्रत्ययः भवति कस्मात् शब्दात् द्व्यञ्जलि इति शब्दात् तस्य अध्यर्थपूर्वदिगोर्लुगुसंज्ञायाम् इत्यनेन सूत्रेण लुक् भवति किमवशिष्यते तदेव अवशिष्यते द्व्यञ्जलि इत्येव अवशिष्यते परन्तु तस्य अर्थस्य तु तत्र उपस्थितिः भवत्येव अतः द्व्यञ्जलिः द्वाभ्याम् अंजलिभ्यां क्रीतः द्व्यञ्जलिः इत्येव भवति तत्र समासान्तः टच् न भवति यतः समासान्तः टच् तद्धितलुकि सति न भवति इति गौरतद्धितलुकि इत्यतः अतद्धितलुकि इति प्रतिषेधस्य अनुवर्तनसामर्थ्यात् इत्यर्थः एवञ्च एतावान् विशेषः अस्मिन् सूत्रे वर्तते इदानीं वयम् अग्रिमं सूत्रं प्रविशामः अग्रिमं सूत्रमपि टच् प्रत्यय विधायकम् एव सूत्रं वर्तते सूत्रम् इत्थं भवति ब्रह्मणो जानपदाख्यायाम् इति तत्र ब्रह्मणः इति पंचमी विभक्तेः एकवचनं जानपदाख्यायाम् इति सप्तमी विभक्तेः एकवचनं भवति टच् अनुवर्तते अन्याः अनुवृत्तयः अन्ये च अधिकाराः पूर्ववत् अत्रापि ज्ञातव्याः तत्र कथयति व्याख्याता जनपदे भवः जानपदः जानपदः इत्यस्य अर्थः आदोच्यते जनपदे यः भवति सः जानपदः भवति जनपदशब्दस्य अर्थः अस्माभिः ज्ञायेत एव मण्डलविशेषवाचकः यत् अद्यत्वे जिल्ला डिस्ट्रिक्ट इत्यादि नाम्ना व्यवह्रियते इत्यादि संज्ञाभिः व्यवह्रियते इत्यर्थः तर्हि जनपदे भवो जानपदः भावप्रधानः निर्देशः नाम अयं भावप्रधानः निर्देशः वर्तते कः जानपदः इति कीदृशः भावप्रधानः अयं निर्देशः इति चेत् एतत् अस्य विषय वचनस्य स्पष्टता उदाहरणं विज्ञाय सूत्रार्थं च विज्ञाय भविष्यति श्रूयताम् कथयति तत्र केन आख्या इत्याकांक्षायां प्रकृतत्वात् समासेन इति लभ्यते तदाह समासेन जानपदत्वम् आख्यायते चेदिति नाम सूत्रार्थः द्रष्टव्यः किं ब्रह्मान्तात् तत्पुरुषात् टच् स्यात् समासेन जानपदत्वम् आख्यायते चेत् इति एवं खलु नाम समासे सति जानपदत्वम् आख्यायते
तदा ब्रह्मान्तात् तत्पुरुषात् तत्र टच् प्रत्ययः भवेत् इति, अन्यथा न। समासे सति जानपदत्वं यदा आख्यायते तदा एव तत्र टच् प्रत्ययः कर्तव्यः। समासविरहे तु जानपदत्वस्य आख्यानं सम्भवति इति कृत्वा समासविरहे टच् न भवति। अपि च तत्पुरुषान्तादेव टच् इत्यपि अधिकारः आयाति खलु। अतः प्रकृते उच्यते, नाम सूत्रार्थः इत्थं क्रियते। तस्य स्पष्टतां कुर्वन् इतोपि अग्रे कथयति व्याख्याता, जानपदत्वम् इत्यनन्तरं ब्रह्मणः इति शेषः। नाम सूत्रार्थं पश्यन्तु अवधानेन। तत्र जानपदत्वम् इति उक्तवान् खलु, तदनन्तरं जानपदत्वं कस्य इति चेत् ब्रह्मणः इति। ब्रह्मणः इति तत्र सूत्रान्तरे निवेशनीयम् इति पदं, तत्पदनिवेशानन्तरं सूत्रार्थः अवगन्तव्यः इत्यर्थः। तर्हि सूत्रार्थः कथं ज्ञातव्यः? ब्रह्मान्तात् तत्पुरुषात् टच् स्यात् समासेन जानपदत्वं ब्रह्मणः आख्यायते चेत्, यदि समासं कृत्वा ब्रह्मणः जानपदत्वम् आख्यायते तर्हि एतादृशः भावः, एतादृशः अर्थविशेषः प्रकृते विवक्षितः अस्ति इति सूत्रार्थद्वारा अस्माभिः ज्ञायते। अवशिष्टः विषयः उदाहरणेन ज्ञास्यते। किं कथ्यते? सुराष्ट्रे ब्रह्मा, सुराष्ट्रब्रह्मः, सुराष्ट्रब्रह्मः इति। ब्रह्म शब्दोऽत्र पुंलिङ्गः। क्व? सुराष्ट्रे सुराष्ट्रे ब्रह्मा। ब्रह्मन् इति शब्दः यः वर्तते सः नपुंसकलिङ्गे अपि भवति, पुल्लिङ्गे अपि भवति। पुल्लिङ्गे तत्र शर्मन्वत् रूपाणि, यथा शर्मा शर्माणो शर्माणः, तद्वत् तत्रापि ब्रह्मा ब्रह्माणौ ब्रह्माणः एवं रूपाणि भवन्ति। अपि च नपुंसकलिङ्गे तु ब्रह्म ब्रह्मणि ब्रह्माणि एवं रीत्या रूपाणि भवन्ति। प्रकृते विग्रहवेलायां दृष्ट्वैव ज्ञायते सुराष्ट्रे ब्रह्मा इति। ब्रह्मा इति प्रयुक्तम्, अतः पुल्लिङ्गम् अस्ति इत्यर्थः। अन्यथा नपुंसकलिङ्गं यदि स्यात् तर्हि तु ब्रह्म इति अकारः अन्ते श्रूयेत इत्यर्थः। ब्रह्मा नाम विप्रः तत्कथयति। ब्रह्मा विप्रः, तत्र अमरकोशस्य प्रामाण्यमपि ददाति। वेदास्तत्त्वं तपो ब्रह्म ब्रह्मा विप्रः प्रजापतिः इति। नाम ब्रह्मः इत्यस्य विप्रः इति, अथवा विप्रः इत्यस्य ब्रह्मः इति नामान्तरं भवति इत्यर्थः। तर्हि सुराष्ट्रे ब्रह्मा इति खलु विग्रहः कृतः। तर्हि तत्र समासः वक्तव्यः। कः समासः वक्तव्यः? तत्पुरुषसमासः खलु वक्तव्यः। तत्पुरुषसमासश्चेत् केन वक्तव्यः चेत् सप्तम्यन्तस्य शौण्डादिभिः सह समासस्तु अस्माभिः पठितः। तत्पुरुषस्य एव भेदे सः कः? सप्तमी शौण्डैः इति समासः। परन्तु प्रकृते ब्रह्मा शब्दस्तु शौण्डादिगणे नान्तर्भवति खलु। अतः किम् उक्तम्? सप्तमीति योगविभागात् समासः। सप्तमीति एकं सूत्रं कुर्मः, शौण्डादि शौण्डैः इति अपरं सूत्रं कुर्मः, तर्हि सप्तमी समर्थेन समस्यते इति सूत्रार्थं विधाय सुराष्ट्रे ब्रह्मा इति सुराष्ट्रे सप्तम्यन्तं ब्रह्मा इत्यनेन समासं समवाप्य सुराष्ट्रब्रह्मन् एतावत् आयातम्। तद् प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं विधाय सुराष्ट्रब्रह्मन् इति आयातम्। ततः इदानीं ब्रह्मान्तत्वम् अस्ति, तत्पुरुषत्वम् अस्य वर्तते। अतः टच् प्रत्ययः समासान्तः कर्तव्यः। सुब्राह्मन् सुब्रह्मन् टच् इति लोपः। ब्रह्मन् इत्यत्र अन् इत्यस्य लोपः भवति। सुब्रह्म सुब्रह्म इति पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन पुंस्त्वम्। अतः सुब्रह्मः सुराष्ट्रब्रह्मः, सुब्रह्म इति न सुराष्ट्रब्रह्मः इति प्रयोगः सिद्ध्यति।
अकारान्तः शब्दः निर्मितः भवति। अतः रामवत् रूपाणि भविष्यन्ति। सुब्रह्मः, सुब्रह्मौ, सुब्रह्माः, सुब्रह्मं, सुब्रह्मौ, सुब्रह्मान् इति। यतः समासान्तः टच् खलु अत्र योजितः, अतः टचः अ अवशिष्टः इति कृत्वा अकारान्तत्वम् अस्य शब्दस्य भवति। अतः एवञ्च सुब्रह्मः, सुराष्ट्रब्रह्मः इति रूपं सिद्ध्यति। जानपदेति किम्? न तत्र उक्तं खलु जानपदत्वं ब्रह्मणः आख्यायते चेदेव समासः खलु। यदि तो जानपदत्वं नाख्यायते तदा तु न। सुब्रह्मः नाम सुराष्ट्रदेशे यः जायते कः विप्रः सः। एवमेव तत्तद्राष्ट्रे जायते यः ब्रह्मा विप्रविशेषः सः तत्तद्राष्ट्रेण समासं विधाय वक्तुं शक्यते। यथा हिमाचले ब्रह्मा हिमाचलब्रह्मः इति वक्तुं शक्यते। हिमाचलदेशे हिमाचलदेशस्य एषः विप्रः इत्यर्थः। अपि च एवं तत्र केरले ब्रह्मा केरलब्रह्मः इति विशिष्टप्रयोगः कर्तुं शक्यते कस्मैचित् विदुषे अथवा कस्मैचित् पण्डिताय एवं वक्तुं शक्नुमः। यः तथा विप्रत्वं भजते यस्मिन् ब्रह्मात्वम् अपि भवति, नाम तथा गुणवान् कश्चन विप्रः इत्यर्थः। तर्हि प्रत्युदाहरणम् आरब्धं खलु। जानपदेति किम्? देवब्रह्मा नारदः। देवानां ब्रह्मा कः? नारदः। न देवानां विप्रः कः? नारदः। तत्र तु जानपदत्वं न गम्यते, जानपदत्वं नाख्यायते। नाम स्टेट् लेवल पंडितः नास्ति एषः। जानपदत्वं नाम स्टेट् लेवल पंडितत्वम् इत्यर्थः। अतः प्रकृतजानपदत्व विवक्षा नास्ति इति कृत्वा समासान्तः टजपि न भवति। अतः देवब्रह्मा नारदः। प्रकृतनारदस्य जानपदत्वं नाख्यायते समासेन, अतः प्रकृते समासान्तोऽपि न भवति इत्यर्थः। अतः प्रत्युदाहरणं वीक्ष्य इतोपि विषयः स्पष्टतां याति। एवञ्च एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं समासान्त टच प्रत्ययस्य टच विधायक टच प्रत्यय विधायकं सूत्रम् अग्रे इतोपि अस्माभिः अवलोक्यते। मन्ये तत्पुरुष प्रकरणे अन्तिमं समासान्त टच प्रत्यय विधायकम् इदं सूत्रम् अस्माभिः पठ्यते। इतः अग्रे तु अन्यानि विधानानि भविष्यन्ति। सत्यम् अन्तिमम् इदं सूत्रम् अस्ति टच विधायकं तत्पुरुष प्रकरणे। सूत्रमस्ति कुमहद्भ्यामन्यतरस्याम् इति। तस्य पदच्छेदं पश्यञ्चेत् तत्र कुमहद्भ्यां पंचमी विभक्तेः द्विवचनं भवति। अन्यतरस्यां सप्तमी विभक्तेः एकवचनं। क्वचित् अव्ययत्वमपि स्वीक्रियते खलु। अन्यतरस्याम् इत्यनेन विभक्तिप्रतिरूपकम् अव्ययत्वमपि स्वीक्रियते। केचन सप्तमी विभक्तेः एकवचनत्वमपि स्वीकुर्वन्ति। अस्तु भवतु। अन्यतरस्यां विकल्पेन इत्यर्थः, विकल्पः इत्यर्थः। तत्र अग्रे आगमिष्यति तत् द्वन्द्वाच्युतगणान्तात् समाहारे
सत्यं तत् द्वन्द्वप्रकरणस्य समासान्त टच् प्रत्ययः तत्रैव वक्ष्यते। भवतु नाम तर्हि अन्तिमम् इदं सूत्रं टच् विधाय टच् इति समासान्तप्रत्ययविधायकम् इदानीं पठामः। तत्र एतत् सूत्रमादाय महान् अग्रे कश्चन विचारः प्रवर्त्स्यति। सर्वोऽपि विचारः क्रमशः अस्माभिः चिन्तयिष्यते। यद्यपि अस्य सूत्रस्य तु तत्र लघु एव कार्यं, परन्तु एतत् सूत्रसम्बद्धम् अग्रिमं सूत्रं यत् पठिष्यते आत्वविधायकम् आन्महतः समानाधिकरणजातीययोः, तत्र सन्ति केचन विचाराः। सद्यः टच प्रत्ययविधिषु तु सामान्याः विचाराः सन्ति, तथा प्रौढाः विचाराः न सन्ति। तथापि सर्वं ऋषिवचनम् इति कृत्वा अस्माकं कृते तु महत्प्रौढम् इत्येव चिन्तनीयम्। ऋषिवचने आदरं स्थापयद्भिः अस्माभिः अस्तु। प्रकृतेऽपि टच् इत्यादिकं सर्वम् अनुवर्तते। सूत्रार्थः कृतः किमुक्तम् आभ्याम् काभ्याम् कुमहद्भ्याम् इति। कु इति शब्दात् परः, महद् इति शब्दात् परः च यः ब्रह्मन् इति शब्दः वर्तते, ब्रह्मणो जानपदाख्यायाम् इत्यतः ब्रह्मणः इत्यपि अनुवृत्तितया स्वीकर्तव्यम्। अतः सः ब्रह्मन् शब्दः यदा कुपूर्वः भवति अपि च महत्पूर्वः भवति तदा समासान्तः टच् प्रत्ययः भवति, विकल्पेन भवति, अन्यतरस्यां विकल्पेन भवति इत्यर्थः। एकस्मिन् पक्षे भवति, अपरस्मिन् पक्षे टच् न भवति इत्यर्थः। एवं किल। तत्र कुब्रह्मेति तत्तु पश्चात्, ततः पूर्वं रूपं साधितम् अस्ति। किं? कुत्सितो ब्रह्मा कुब्रह्मः इति। कुत्सितः ब्रह्मा इति विग्रहः कुगतिप्रादयः इत्यनेन समासः, तत्पुरुषसमासः। कुत्सितार्थे कु इति उपयुज्यते। तत्र कु ब्रह्मन् इत्यवस्थायां कुमहद्भ्यामन्यतरस्याम् इत्यनेन टच् टचि नस्तद्धिते इत्यनेन टिलोपः। कुब्रह्म कुब्रह्म सु सस्य रुत्व विसर्गे कुब्रह्मः कुब्रह्मौ कुब्रह्माः कुब्रह्मम् कुब्रह्मौ कुब्रह्मान कुब्रह्मेन ब्रह्मे ब्रह्मे अणत्वं भविष्यति वा न भविष्यति? ब्रह्मे अट् भविष्यति। ब्रह्मेण कुब्रह्मेण चतुर्थी कुब्रह्माय पंचमी कुब्रह्मात् कुब्रह्मस्य कुब्रह्मे एवं रीत्या रूपाणि ज्ञातव्यानि। समासान्त कुब्रह्म समासान्त टजन्त टच् इति समासान्त कुब्रह्म शब्दस्य इत्यर्थः। अग्रे रूपं दत्तं किं? कुब्रह्मा। तत्तु टजभावे रूपं कथयति। टजभावे रूपं कुगतिप्रादयः इति समासः। टजन्तं रूपं पश्चात् कथयन् अस्ति। कः? व्याख्याता। यद्यपि मूले टजन्तः प्रयोगः आदौ उक्तः, किं? कुब्रह्मः। टजरहितः प्रयोगः अनन्तरम् उक्तः, कुब्रह्मा इति। टच् युक्तः प्रयोगस्तु अस्माभिः साधितः, टच् रहितः प्रयोगः साधनीयः। तत्र किं? तत्र तद् कुब्रह्मन् इति शब्दः भवति, ततः सुप्रत्ययः भवति, उपधा दीर्घः भवति, नलोपः सुलोपः कुब्रह्मा इति अवशिष्यते, इत्येव अवशिष्यते, तावदेव। एवं किल। तत्र कु शब्द पूर्वकस्य व्यवस्था दृष्टा, रूपद्वयं च दृष्टं ज्ञातम्। इदानीं महत्पूर्वस्य ब्रह्मन् शब्दस्यापि प्रयोगः द्रष्टव्यः अस्ति खलु। एवं खलु। तत्र प्रयोगः निर्मास्यते महाब्रह्मः इति टच् पक्षे महाब्रह्मा इति
टजभावपक्षे एवं खलु तत्र कथयति नाम अथ महत्पूर्वस्य टज्विकल्पम् उदाहरिष्यन् विशेषमाह महत्पूर्वकस्य टज्विकल्पेन रूपद्वयम् उदाहरिष्यते ग्रन्थकर्ता तत्र अस्ति कश्चन विशेषः कोऽसौ विशेषः इति चेत् आन्महतः समानाधिकरणजातीययोः इति सूत्रे तत्र सन्धिविशेषाः बहवः ते विशेषाः इदानीं क्रमशः श्रोतव्याः षष्ठाध्यायः अस्ति तृतीयः पादः वर्तते षट्चत्वारिंशत्तमम् इदं सूत्रं भवति किम् आन्महतः समानाधिकरणजातीययोः पदच्छेदः द्रष्टव्यः अपि च बुद्धेः एकस्मिन् कोणे कुमहद्भ्यामन्यतरस्याम् इत्यपि भवतु तत्र कुपूर्वस्य उदाहरणं दृष्टं वर्तते इदानीं महत्पूर्वस्य उदाहरणं द्रष्टव्यं वर्तते महाश्चासौ ब्रह्मा च इति विग्रहे सति महत् सु ब्रह्मन् सु इत्यवस्थायां तत्र समासः केन सन्महत्परमोत्तमोत्तकृष्टाः पूज्यमानैः इत्यनेन वा सत्यं तेनैव सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः इत्यनेन समासः प्रायुसंज्ञा सुब्लुकु महत् ब्रह्मन् इत्यवस्थायां स्मः इत्यवस्थायां तत्सर्वम् अग्रेपि वक्ष्यते परन्तु तत्सर्वम् अस्माकम् अस्य सूत्रस्य आरम्भात् पूर्वं बुद्धौ एकत्र दृढं भवतु यतः तत्र विचारः तदर्थम् अयं विशेषः विधिः आरभ्यमाणः अस्ति अधुना इत्यर्थः तत्र आत् इति प्रथमं पदं पञ्चमी विभक्तेः एकवचनम् अ इति अकारान्तस्य शब्दस्य पञ्चमी विभक्तेः एकवचनं भवति महतः इति षष्ठी विभक्तेः एकवचनम् अस्ति समानाधिकरणजातीययोः इति सप्तमी विभक्तेः द्विवचनं भवति समानाधिकरणञ्च जातीयश्च जातीय इति कश्चन प्रत्ययः समानाधिकरणजातीययौ तयोः समानाधिकरणजातीययोः इति सप्तमी विभक्तेः द्विवचनं भवति एवं किल व्याख्याम् अनुसरामः पदच्छेदं दृष्ट्वा अलुगुत्तरपदे इति उत्तरपदाधिकारस्थम् इदं सूत्रम् नाम उत्तरपदे इत्यस्य अधिकारः अत्र अस्ति इत्यर्थः षष्ठाध्यायस्य तृतीयः पादः तत्र आद्यमेव सूत्रं किम् अलुगुत्तरपदे इति अतः तस्मिन् अधिकारे इदम् अन्तर्भवति इत्यर्थः कथयति उत्तरपदे इत्यनुवृत्तं समानाधिकरणपदे अन्वेति न तु जातीय इति अन्वेति न तु जातीय इति तस्य प्रत्ययत्वात् जातीय इत्यत्र तस्य अन्वयः अस्ति इति न परन्तु समानाधिकरणे इत्यत्रैव अन्वयः कस्य उत्तरपदे इति जातीय इत्यत्र कुतः नाम जातीय इति पदं नास्ति जातीय इति प्रत्ययः वर्तते अतः तेन सह अन्वयः भवितुं नार्हति कस्य कस्य उत्तरपदे इत्यस्य तदाह किमाह महत आत्वमित्यादिना महाब्रह्म इति नाम सूत्रार्थः उक्तः कः सूत्रार्थः उक्तः महतः आकारः अन्तादेशः महतः आत् महतः आकारः अन्तादेशः नाम अन्त्यस्य स्थाने अयमादेशः कुतः अलोन्त्यस्य इति परिभाषाबलात् यतः महतः इत्यत्र षष्ठी खलु श्रूयमाणा वर्तते अतः षष्ठ्याः नियामिका परिभाषा का अलोन्त्यस्य इति उपतिष्ठते इत्यर्थः अकारः अन्तादेशः स्यात्
समानाधिकरणे उत्तरपदे जातीये च परे समानाधिकरणम् उत्तरपदं यदा भवति तदा उत्तरपदं यदा परे भवति तदा उत्तरपदं नाम परे एव भवति सर्वदा अतएव तद् उत्तरपदं जातीये च परे नाम जातीय प्रत्यये च परे इति सूत्रस्य अर्थः। उदाहरणं महाब्रह्म इति महाब्रह्म इति च तत्र कथयति महाश्चासौ ब्रह्म चेति विग्रहः सन्महत्परमोत्तमोत्कृष्टाः पूज्यमानैः इत्यादिना समासः। तदेव स्थितिः का महत् ब्रह्मन् इति ततः आन्महतः समानाधिकरणजातीययोः इत्यनेन सूत्रेण आत्वं महत् इति तकारस्य आ इति मह आ अपि च ब्रह्मन् सवर्णदीर्घः महाब्रह्मन् इत्यवस्थायां कुमहद्भ्यामन्यतरस्याम् इत्यनेन एकस्मिन् पक्षे टच् टिरोपः न स्तद्धिते महाब्रह्म परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः प्रकृते ब्रह्म इति शब्दः पुल्लिङ्गे स्वीकृतः इति कृत्वा परवल्लिङ्गता भवति। अतः तजन्तस्य सिद्धस्य शब्दस्य अपि पुल्लिङ्गान्तत्वं भवति पुल्लिङ्गत्वं भवति इत्यर्थः। अतः महाब्रह्म इति प्रयोगः क्रियते। महाब्रह्म अकारान्त पुल्लिङ्गशब्दवत् रूपाणि भवन्ति इत्यर्थः। पक्षे महाब्रह्मेति टजभावे आत्वे रूपं यत्र टच् न भवति तत्र आत्वं तु भवति। टजभावे आत्वाय क्लेशो नास्ति आत्वं तु भवति। टच् यत्र न भवति तत्र तस्य अभावे आत्वे इदं रूपं सिद्ध्यति इत्यर्थः। तत्र कथयति अग्रे एतावता कुमहद्भ्यामन्यतरस्याम् इति सूत्रस्थः विषयस्तु समाप्तिं याति परन्तु तत्र कश्चन विशेषः कथनीयः अस्ति। कस्मिन् विषये आन्महतः समानाधिकरणजातीययोः इत्यस्मिन् विषये। अतः तं विशेषं स्वीकृत्य अत्र अधुना विचारः प्रवर्तते। कथयति व्याख्याता अवतरणिकां बध्नाति अथ प्रसंगात् उक्तम् आत्वविधिं प्रपञ्चयिष्यन् समानाधिकरणे पुनरुदाहरति। नाम अत्र आत्वविधिः इतोपि सम्यक्तया प्रपञ्चनीयः वर्तते। तत्र सन्ति बहवः पूर्वपक्षाः तेषां च उत्तरपक्षत्वेन समाधानं वक्तव्यं वर्तते। अतः एकमुदाहरणं तु दत्तं किम् कुमहद्भ्यामन्यतरस्याम् इत्यस्य टजन्तः टजभावपक्षीयश्च तत्र प्रयोगः साधितः सत्यं परन्तु पुनरपि नाम समानाधिकरणे सति पुनरपि एकम् उदाहरणं दीयते। किमर्थं नाम तदुदाहरणमादाय इतोपि अस्य आत्वविधेः प्रपञ्चविस्तारः तत्र न आत्वविधेः विस्तारः इतोपि कर्तव्यः वर्तते। तत्र ज्ञातव्यं बहु किमपि अस्ति। अतः किमुदाहरति तत्र मूले महादेव इति महादेवः महाश्चासौ देवश्च सन्महत् परमोत्तमोत्कृष्टः इत्यादिना समासः आन्महतः समानाधिकरणजातीययोः। यथा अत्र समानाधिकरणत्वं वर्तते कस्य देव यथा महाब्रह्म इत्यत्र उत्तरपदस्य समानाधिकरण्यत्वम् आसीत् केन महत् इति शब्देन तद्वत् अत्रापि समानाधिकरण्यं वर्तते केन देव इति शब्देन सह। समानाधिकरण्यं च अस्माभिः पूर्वकाले सर्वजगत्पुराणनवकेवला समानाधिकरणेन इत्यादितः आरभ्य बहुत्र विस्तरेण समानाधिकरणशब्दस्य अर्थः प्रतिपादितः अस्ति। सः स्मर्तव्यः। अस्तु एवञ्च महादेवः इत्यपि सिद्ध्यति आत्वं भवति केन आत्व समानाधिकरणजातीययोः आन्महतः समानाधिकरणजातीययोः इति न आत्वं सिद्ध्यति। अतः महादेवः इति प्रयोगः सिद्ध्यति। तत्र अग्रे जातीये उदाहरति
जातीये परतः समानाधिकरण जातीययोः इत्युक्तं खलु अतः जातीयरि प्रत्यये परतः अपि उदाहरणं कथयति किं महाजातीयः इति कोऽर्थः महत्सदृशः इत्यर्थः कुतः एतादृशः अर्थः प्रकारवचने जातीयर् इति तत्र प्रकारवचनत्व नाम सादृश्यम् इत्युच्यते तदस्माभिः तदपि बहुतः पूर्वं चर्चितं तत्तत् प्रसङ्गानुरोधेन यत्र विचारः प्रवृत्तः एवं तर्हि महत्सदृशः इत्यर्थः कस्य महाजातीयः इत्यस्य तर्हि प्रकारवचने जातीरिति न जातीयप्रत्ययः भवति जातीयरः जातीय इति अवशिष्यते कस्मात् शब्दात् भवति महत् इति शब्दात् भवति महत् जातीय इत्यवस्थायाम् आन्महतस्समानाधिकरणजातीययोः इत्यनेन सूत्रेण महत् इति शब्दस्य तकारस्य आत्वं भवति अतः मह आ जातीय जातीयर इति प्रत्ययः च रित् र इति यस्य च रित् तत्र र इत्यस्य इत्वात् लोपः भवति अतः तत्र आत्वं सवर्णदीर्घश्च भवति महाजातीय सूसस्य ऋत्वे विसर्गे महाजातीयः इति प्रयोगः सिद्ध्यति इति तत्र इदानीम् अग्रे विचाराः आरभ्यन्ते प्रत्युदाहरणम् आदौ चिन्त्यते किमुच्यते समानाधिकरणे किम् समानाधिकरणे इति किमर्थमुच्यते भोः का अपेक्षा समानाधिकरणे इति वचनस्य अपेक्षा एव का चेत् अपेक्षा अस्ति भोः यत्र असामानाधिकरणापन्नः वर्तते असमानाधिकरणापन्नं वर्तते उत्तरपदं तत्र आपन्न ये तदर्थं समानाधिकरण्यम् इति अपेक्षितम् अस्तु तर्हि तादृशं किमुदाहरणं तद्द्रष्टव्यं वर्तते आदौ तत्र तदेव नाम आदौ ग्रन्थकारस्य शैली या वर्तते तां शैलीं पुरस्कृत्य प्रत्युदाहरणारम्भं करोति किं समानाधिकरणे किमिति नाम समानाधिकरणे इति न पठ्यताम् सूत्रमेतावदेव भवतु कियद् आन्महतो जातीये च आन्महतो जातीये च इत्येव अस्तु तथा चेत् का अव्यवस्था भविष्यति सा तु अचिरेणैव ज्ञास्यते कथयति किं चकारात् उत्तरपदसमुच्चये सति महतः आत्वं स्यात् उत्तरपदे जातीये च परतः इत्यर्थलाभादेव महादेव इत्यादि सिद्धेः किं समानाधिकरणेन इति प्रश्नः अवगतं वा नाम समानाधिकरण इति ग्रहणं मास्तु सूत्रम् एतावदेव क्रियताम् कियत् आन्महतः जातीये च तत्र च ग्रहणेनैव उत्तरपदसमुच्चयः भविष्यति नाम उत्तरपदे परतः इत्यर्थः लप्स्यते यः अधिकारः आगच्छन्नस्ति तस्य अर्थलाभ पुष्टिकरणं च ग्रहणेन भविष्यति इति तदेव उत्तरपदसमुच्चये सति तर्हि सूत्रार्थः यः अपेक्षितः सः लप्स्यते पुनः अपेक्षितरूपस्य सिद्धिरपि भविष्यति इति महतः आत्वं स्यात् नाम महत् शब्दस्य आत्वं भविष्यति अपि च उत्तरपदे जातीये च परतः इत्यर्थलाभादेव नाम इति अर्थलाभात् एव नाम एतावन्तम् अर्थं कृत्वैव महादेवः इत्यादि सिद्धेः नाम महादेवः इति सिद्धं भविष्यत्येव खलु इत्यादि सिद्धेः किं समानाधिकरणेन इति प्रश्नः अतः समानाधिकरणेन इति कुतः कर्तव्यं भोः नापेक्षितं खलु इति प्रश्नः नाम इति प्रश्नस्य अभिप्रायः कस्य प्रश्नस्य प्रत्युदाहरणाय अथवा समानाधिकरण इति ग्रहणस्य चारितार्थ्यम् अस्ति वा न वा प्रयोजनमस्ति वा न वा इति नाम तत् किमर्थं पठितम् इति प्रश्नस्य अयमाशयः कस्य प्रश्नस्य मूले यः प्रश्नः कृतः कः समानाधिकरणे किम् इति तर्हि तत्र कथयति महतः सेवा महत्सेवेति
इति कथयति। नाम महतः यदि समानाधिकरणम् इति न क्रियेत तर्हि महतः सेवा इत्यत्रापि आत्मं भविष्यति भोः तत्र कथयति। अत्र षष्ठीसमासे आत्मनिवृत्त्यर्थं प्रकृते षष्ठीसमासः वर्तते। षष्ठीसमासे च सति सामानाधिकरण्यं न भवति। सामान्येन सामानाधिकरण्यं वयमेवं परिचिनुमः नाम पूर्वोत्तरपदयोः समाना विभक्तिः भवति। तर्हि प्रकृते महतः सेवा इति यथा महाश्चासौ ब्रह्मा च इतिवत् नास्ति तत्र, अथवा महाश्चासौ देवश्च इतिवत् नास्ति तत्र तु पूर्वोत्तरपदयोः समानाधिकरण्यम् आसीत्। परन्तु प्रकृते तु पूर्वोत्तरपदयोः सामानाधिकरण्यं नास्ति खलु। महतः इति षष्ठ्यन्तं, सेवा इति प्रथमान्तं, पुनः महान् कश्चन अन्यः जनः, सेवा इति काचित् अन्या। अतः सुतरां समानाधिकरण्यं नास्ति एव। तर्हि समानाधिकरणेन इति पदनिवेशः यदि सूत्रेण क्रियेत तर्हि महतः सेवा इत्यादिषु महत् सेवा सु समासः प्रायसंज्ञा सुब्लुक् महत् सेवा इत्यवस्थायाम् असामानाधिकरण सेवा असामानाधिकरणयुक्त सेवा इति पदे परतः अपि आत्मं भवति। तथा चेत् महत्सेवा इति रूपं न चेत्स्यति, महासेवा इत्येव आयास्यति, तत्तु नापेक्षितम्। तथा चेत् प्रयोगश्रवणेन महती चासौ सेवा इति सम्भ्रमः च भविष्यति कस्य श्रोतुः। परन्तु महत्सेवा इति कथनेनैव तत्र ज्ञातं भविष्यति। नाम प्रकृते आत्मन्न जातम् इति कृत्वा सामानाधिकरणविषयः नास्ति एषः, असमानाधिकरणविषयः। ततः महतः सेवा इत्येव प्रकृतिविग्रहः वर्तते। अतः सूत्रे सामानाधिकरण इति ग्रहणं यदि न कृतं तर्हि महतः सेवा इत्यत्र महतः सेवा इत्यनयोः असामानाधिकरणयोः पूर्वोत्तरपदयोः सतोः तत्र पूर्वपदस्य महत् इत्यस्य तकारस्य आत्मं भविष्यति। महासेवा इति अनिष्टः प्रयोगः भविष्यति, अनिष्टप्रयोगलाभो स्यात्। तन्मा भूत् एतदर्थं सूत्रे समानाधिकरणम् इति क्रियते ग्रहणं, नाम इत्यस्य पदस्य ग्रहणं क्रियते इत्यर्थः। एवं खलु। एतावान् विचारः प्रत्युदाहरणपर्यन्तः प्रकृते कृतः वर्तते। इदानीम् अग्रे अत्र अस्ति कश्चन विचारविशेषः। अग्रिमस्य विचारस्य अवगमनाय अस्माभिः ऊञ्चपदे इति सूत्र तत्र सन्धिप्रकरणेषु ऊञ्चपदे इति सूत्रपठनवेलायां किञ्चित् इव इङ्गितमात्रेणेव लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणम् इति परिभाषायाः चर्चा कृता आसीत्। मन्ये श्रोतारः भवन्तः स्मरेयुः। सा परिभाषा अत्र स्मर्तव्या। अत्र साक्षात् पठितैव वर्तते सा परिभाषा प्रकृते पठिष्यते। परन्तु तदा ऊञ्चपदे इति सूत्रस्थविचारस्य अवगमनाय सेयं परिभाषा अस्माभिः विस्तरेण तत्र चर्चिता आसीत्। नाम अस्य किञ्चित् सामान्येन उदाहरणमपि दृष्टमासीत्, अपि च सङ्गतिः अपि कृता आसीत्। सा चैषा परिभाषा किञ्चित् अस्माभिः पुनः स्मर्तव्या। ततः परमेव प्रकृते का विवक्षा वर्तते ग्रन्थकर्तुः सा विवक्षा अस्माकं स्फुटतां यास्यति। अतः तस्याः परिभाषायाः स्मरणं, तस्याः परिभाषायाः कः अर्थः, प्रकृते तस्याः तां परिभाषां स्वीकृत्य कः विचारः क्रियमाणः वर्तते
तत्सर्वमपि परस्परं यतः अन्तःसम्बन्धं संस्थाप्य विषयः स्फुटतां यास्यति। अद्य तावत् वयं आन्महतः समानाधिकरणजातीययोः इत्यस्य सूत्रस्य प्रत्युदाहरणपर्यन्तमेव अस्मिन् पाठे चर्चाम् अकार्ष्म। सद्यः अत्रैव मङ्गलं विधाय अग्रिमं विचारम् अग्रिमे पाठे वयं द्रक्ष्यामः। अत्रैव कुर्मः अधुना मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः पुनः नमस्कारः। तिष्ठामः।